माणिक्यतरणिनिलयां मध्ये तस्यामदारुणकपोलाम् अमृतेशीत्यभिधानाम् अन्तः कलयामि वारुणीं देवीं सौवर्णके निपातनहस्ताः सौन्दर्यगर्विता देव्यः तत्परितस्थितबाजो वितरन्त्वास्माकमायुषं वृद्धिं तस्य वृषद्वशयोजनदूरे अहङ्कारसालमतितुङ्गं वन्दे तयोश्च मध्ये कक्ष्यां वलमानमलयपवमानां विनमो विमर्शवापीं सौषुम्नासुधास्वरूपिणीं तत्र वेलातिलङ्गिवीचे कोलाहलभरितकुलवनवाटीं तत्रैव सलिलमध्ये तापिञ्चदलप्रपञ्चसुषमाभां श्यामलकञ्चुकलसेतां श्यामां विदुबिम्बडम्बरहरास्याम् आभुग्नमश्रुनचिल्ली हसितायुग्मशरकार्मुकविलासां मन्दस्मितं चितमुखीं मणिमयताटङ्कमण्डितकपोलां कुरुविन्दतरणिनिलयां कूलाचलस्पर्तिकुचनमन्मद्यां कुङ्कुमविलप्तगात्रीं कुरुकुळ्ळां मनसि कुर्महे सततं तत्सालोत्तरभागे भानुमयं वप्रमाश्रये दीप्रं मद्यं तु विमलमनयोर्मन्ये विक्रान्तमातपोद्गारम् तत्र कुरुविन्दपीठे तामरसे कनककर्णिकाघटिते आसीनमरुणवासनम् आम्लानप्रसवमालिकाभरणम् चक्षुस्मतिप्रकाशनशक्तिच्छाया समारचितकेळीं माणिक्यमकुटरम्यं वन्दे मार्ताण्डभैरवं हृदये।